अस्य श्री अङ्गारककवचमहामन्त्रस्य विरूपाक्ष ऋषिः, अनुष्टुप् छन्दः, अङ्गारको देवता, अं बीजं, सं शक्तिः, रं कीलकं। मम अङ्गारकप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। आं अङ्गुष्ठाभ्यां नमः। ईं तर्जनीभ्यां नमः। ॐ मध्यमाभ्यां नमः। ऐं अनामिकाभ्यां नमः। औं कनिष्ठिकाभ्यां नमः। अः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। आं हृदयाय।